श्रीगुरुभ्यो नमः। हरिः ओम्। अथ तृतीयकाण्डे द्वितीयः प्रश्नः प्रारम्भः। ओम् यो वै पवमानानामन्वारोहान् विद्वान् यजतेऽनुपवमानानारोहति न पवमानेभ्यो वच्छिद्यते श्येनोऽसि गायत्र छन्दा अनुत्वारभे स्वस्ति मा सम्पारय सुपर्णोऽसि त्रिष्टुप्छन्दा अनुत्वारभे स्वस्ति मा सम्पारय सघासि जगति छन्दा अनुत्वारभे स्वस्ति मा सम्पारयेत्याहैते वै पवमानानामन्वारोहास्तान् य एवं विद्वान् यजतेऽनुपवमानानारोहति न पवमानेभ्यो वच्छिद्यते यो वै पवमानस्य सन्ततिं वेद सर्वमाजुरेति न पुराजुषः प्रमीयते पशुमान् भवति दते प्रजां पवमानस्य ग्रहा गृह्यन्तेऽथवा अस्यैते गृहीता द्रोणकलश आधवनीयः पूतभृत्तान् यदगृहीत्वोपागृह्यात् पवमानं विच्छिद्यात् तं विच्छिद्यमानमध्वर्योः प्राणो न विच्छिद्येतोपजामगृहीतोऽसि प्रजापतये त्वेति द्रोणकलशमभिमृशेदिन्द्राय त्वेत्याधवनीयं विश्वेभ्यस्त्वा देवेभ्यगिति पूतभृतं पवमानमेव तत्सन्तनोति सर्वमाजुरेति न पुराजुषः प्रमीयते पशुमान् भवति विन्दते प्रजां त्रीणि वावसवनान्यथ तृतीयकुंसवनमवलुम्पन्त्यनगुंशु कुर्वन्त उपागुंशुगुं हुत्वोपागुंशु पात्रे गुंशुमवास्य तन्तृतीयसवनेऽपि सृज्याभिषुणुयाद्यदाप्याजयति तेनागुंशुमद्यदभिषणोति तेनर्जीष सर्वाण्येव तत्सवनान्यगुंशुमन्ति शुक्रवन्ति समावद्वीर्याणि करोति द्वौ समुद्रौ विततावचूर्यौ पर्यावर्तेते जठरेव पादाः तयोः पश्यन्त्यो अतियन्त्यन्यमपश्यन्तः सेतुनातियन्त्यन्यम् द्वे द्रधसि सतती वस्त एकः केशी विश्वा भुवनानि विद्वान् तिरोधायैत्यसितं वसानः शुक्रमा दत्ते अनुहाय जार्यै देवा वै यद्यज्ञे कुर्वत तदसुरा अकुर्वत ते देवा एतं महायज्ञमपश्यन्तमतन्वताग्निहोत्रं व्रतमकुर्वत तस्माद्विव्रतस्याद्वृह्यग्निहोत्रं जुह्वति पौर्णमासं यज्ञमग्निशोमीजं पशुमकुर्वत दार्ष्यै यज्ञमाग्नेयं पशुमकुर्वत वैश्वदेवं प्रातः सवनमकुर्वत वरुणप्रखासान् माध्यन्दिनगुंसवनगुंसाकमेधान् पितृयज्ञं त्र्यम्बकागस्तृतीयसवनमकुर्वत तमेषामसुरा यज्ञमन्ववाजिगागुंसन्तन्नान्ववाजन्ते ब्रुवन्नध्वरतव्या वाजिमे देवा अभूवन्निति तदध्वरस्याध्वरत्वं ततो देवा अभवन् परासुराज एवं विद्वान् सोमेन यजते भवत्यात्मना परास्य भ्रातृव्यो भवति परिभूरग्निं परिभूरिन्द्रं परिभूर्विश्वान् देवान् परिभूर्मागुंसः ब्रह्मवर्चसेन स नः पवस्वशङ्गवेशञ्जनाय शमर्वते शगुंराजन्नोषधीभ्योच्छिन्नस्य ते रजपते सुवीर्यस्य राजस्पोषस्य ददितारस्याम तस्य मेरास्वदस्य ते भक्षीयतस्य तगिदमुन्मृजे प्राणाय मे वर्चोदा वर्चसे पवस्वापानाय व्यानाय वाचे दक्षक्रतुभ्यां चक्षुर्भ्यां मे वर्चोदौ वर्चसे पवेथागश्रोत्रायात्मनेङ्गेभ्य आयुषे वीर्याय विष्णोरिन्द्रस्य विश्वेशान् देवानां जठरमसि वर्चोदा मे वर्चसे पवस्वकोऽसि को नाम कस्मै त्वा कायत्वायन्त्वा सोमेनातीतृपय्यन्त्वा सोमेनामीमदगुं सुप्रजाः प्रजया भूयासगुं सुवीरो वीरैः सुवर्चा वर्चसा सुपोषः पोषैर्विश्वेभ्यो मे रूपेभ्यो वर्चोदा वर्चसे पवस्वतस्य मेरास्वतस्य ते भक्षीयतस्य तगिदमुन्मृजे बुभूषण्णवे क्षेतैष वै पात्रिजः प्रजापतिर्यज्ञः प्रजापतिस्तमेव तर्पयति स एनं तृप्तो भूत्याभिपवते ब्रह्मवर्चसकामो वे क्षेतैष वै पात्रिजः प्रजापतिर्यज्ञः प्रजापतिस्तमेव तर्पयति स एनं तृप्तो ब्रह्मवर्चसेनाभिपवत आमयाव्यवे क्षेतैष वै पात्रिजः प्रजापतिर्यज्ञः प्रजापतिस्तमेव तर्पयति स एनं तृप्त आयुषाभिपवतेऽभिचरन्नवे क्षेतैष वै पात्रिजः प्रजापतिर्यज्ञः प्रजापतिस्तमेव तर्पयति स एनं तृप्तः प्राणापानाभ्यां वाचो दक्षक्रतुभ्यां चक्षुरुभ्यः आयुषोऽन्तरे तिताजक्प्रधन्वती स्फ्यस्वस्तिर्विघनः स्वस्तिः परशुर्वेदिः परशुर्न स्वस्तिः यज्ञया यज्ञकृतस्थते मास्मिन् यज्ञ उपह्वजध्वमुपमाद्या वा पृथिवीह्वजेतामुपास्तावः कलशः सोमो
अग्निरुपदेवा उपयज्ञ उपमाहोत्रा उपहवेः पयन्तान्नमोऽग्नये मखघ्ने मखस्य माजशोर्यादित्या हवनीयमुपतिष्ठते यज्ञो वै मखो यज्ञं वा वसतदहं तस्मा एव नमस्कृत्य सदः प्रसर्पत्यात्मनो नार्त्यै नमो रुद्राय मखघ्ने नमस्कृत्यामापाहीत्याग्नीध्रं तस्मादेव नमस्कृत्य सदः प्रसर्पत्यात्मनो नार्त्यै नम इंद्राय मखघ्न इंद्रियं मे वीर्यं मा निरवधीरिति होत्रीयमाशुष मे वैतामाशा आस्तगिन्द्रिकस्य वीर्यस्यानिर्घाता जजावि देवताः सदस्यार्तिमार्पयन्ति यस्ता विद्वान् प्रसर्पति न सदस्यार्तिमार्च्छति नमोऽग्नये मखघ्न इत्याहैता वै देवताः सदस्यार्तिमार्पयन्ति ताय एवं विद्वान् प्रसर्पति न सदस्यार्तिमार्च्छति दृढे स्थः शिथिरे समीची मा गुंहसस्पातकुं सूर्यो मा देवो दिव्यादगुंहसस्पातु वायुरन्तरिक्षादग्निः पृथिव्या यमः पितृभ्यः सरस्वती मनुष्येभ्यो देवी द्वारौ मामासन्ता आप्तन्नमः सदसे नमः सदसस्पतये नमः सखीनां पुरोगाणां चक्षुषे नमो दिवे नमः पृथिव्या अहेदैधिषव्यो ततस्तिष्ठान्यस्य सदने सीद योऽस्मत्पाकतर उन्निवत उदुद्वतश्चकेतं पातं आद्या वा पृथिवी अद्याह्नः सदो वै प्रसर्पन्तं पितरोऽनुप्रसर्पन्ति त एनमीश्वरा हि गुंसितोः सदः प्रसृप्य दक्षिणार्धं परे क्षेतागन्धपितरः पितृमानहं युष्माभिर्भूयासगुं सुप्रजसो मया यूयं भूयास्तेति तेभ्यगेव नमस्कृत्य सदः प्रसर्पत्यात्मनो नार्त्यै भक्षे हिमाविशदीर्घायुत्वाय शन्तनुत्वाय रागस्पोषाय वर्चसे सुप्रजास्त्वाये हि वसो पुरो वसो प्रजो मे हृदोऽस्यश्विनोऽस्त्वा बाहुभ्यागुं सघ्यासन् प्रचक्षसन्त्वा देव सोमसुचक्षा अवक्ष्येषं मन्द्रा विभूतिः केतुर्यज्ञानां वाग्जुषाणा सोमस्य तृप्यतु मन्द्रास्वर्वाच्यति तिरणाहदशीर्ष्णि वाग्जुषाणा सोमस्य तृप्यत्वे हि विश्वजर्षणे शम्भोर्मजोभो स्वस्ति मा हरिवर्णप्रचरक्रत्वे दक्षाय राजस्पोषाय सुवीरतायै मामा राजन् विबीभिषो मामेहार्दित्विषावधीः वृषणे शुष्मायाजुषे वर्चसे वसुमद्गणस्य सोमदेवते मतिविदः प्रातः सवनस्य गायत्र छन्दस इन्द्रपीतस्य नराशगुंसपीतस्य पितृपीतस्य मधुमत उपहूतस्योपहूतो भक्षयामि रुद्रवद्गणस्य सोमदेवते मतिविदो माध्यन्दिनस्य सवनस्य तृष्टुप्छन्दस इन्द्रपीतस्य नराशगुंसपीतस्य पितृपीतस्य मधुमत उपहूतस्योपहूतो भक्षयाम्यादित्यवद्गणस्य सोमदेवते मतिविदस्तृतीयस्य सवनस्य जगति छन्दस इन्द्रपीतस्य नराशगुंसपीतस्य पितृपीतस्य मधुमत उपहूतस्योपहूतो भक्षयामि आप्यायस्व समेत ते विश्वतः सोमवृष्टयं भवावाजस्य संगथे हिन्वमे गात्रा हरिवो गणान् मे मा वितीदृशः शिवो मे सप्तऋषीनुपतिष्ठस्व मामे वाङ्नाभिमतिगाः अपामसोपममृता अभूमादर्श्मज्योतिरविदाम देवान् किमस्मान् कृणवतरातः किमु धूर्तिरमृतमर्त्यस्य यन्म आत्मनो मिन्दाभूदग्निस्तत्पुनराः आर्जातवेदा विजर्षिणिः पुनरग्निश्चक्षुरदात् पुनरिन्द्रो बृहस्पतिः पुनर्मे अश्विना युवञ्चक्षुराधत्तमक्ष्योः इष्टजदशस्ते देवसोमस्तुतस्तोमस्य शस्तोक्थस्य हरिवत इन्द्रपीतस्य मधुमत उपहूतस्योपहूतो भक्षयामि आपूर्यास्थामापूरयत प्रजया तथनेन च एतत्ते ततजे चत्वामन्वेदत्ते पितामह प्रपितामहजे चत्वामन्वत्र पितरो यथा भागं मन्दध्वं नमो वः पितरो रसाय नमो वः पितरः शुष्माय नमो वः पितरो जीवाय नमो वः पितरस्वथायै नमो वः पितरो मन्यवे नमो वः पितरो घोराय पितरो नमो वोज एतस्मिन् लोके स्थयुष्मागस्तेनु येऽस्मिन् लोके मान्तेनु ज एतस्मिन् लोके स्थयूयन्तेषां वसिष्ठा भूयास्त येऽस्मिन् लोके हन्तेषां वसिष्ठो भूयासं प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तु वजग्स्यामपतयोरयीणां देवकृतस्यैन सो भजज नमसि मनुष्यकृतस्यैन सो भजज नमसि पितृकृतस्यैन सो भजज नमस्यप्सुधौतस्य सोमदेवते नृभिस्तुतस्येष्टयुजस्तुतस्तोमस्य ह्रस्तोत्थस्य यो भक्षो अश्वस निर्यो गोसनिस्तस्य ते पितृभिर्भक्षं कृतस्योपहूतस्योपहूतो भक्षयामि महेनां वजोस विश्वेशां देवानां तनूररुध्यासमद्य वृषतीनां ग्रहं वृषतीनां ग्रहोऽसि विष्णोर्हृदयमस्येकमिष विष्णुस्त्वानुविचक्रमे भूतिर्दध्नाकृतेन वर्धतान्तस्य मेष्टस्य वीतस्य द्रविणमागं या ज्योतिरस वैश्वानरं कृष्णये दुग्धं यावती द्यावा पृथिवी महित्वा यावच्च सप्तसिन्धवो वितस्थुः तावन्तमिन्द्रते ग्रहगुं सहोर्जागृह्णां यस्तृतं
यत्कृष्णशकुनः पृषदाज्यमपमृषेत् शूद्र अस्य प्रमाजुकास्युर्यच्छ्वापमृषेत् चतुष्पादोऽस्य पशवः प्रमाजुकास्युर्यत्स्कन्देद्यजमानः प्रमाजुकः स्यात् पशवो वै पृषदाज्यं पशवो वा एतस्य स्कन्दन्ति यस्य पृषदाज्यग्स्कन्दति यत्पृषदाज्यं पुनर्गृह्णाति पशूनेवास्मै पुनर्गृह्णाति प्राणो वै पृषदाज्यं प्राणो वा एतस्य स्कन्दति यस्य पृषदाज्यग्स्कन्दति यत्पृषदाज्यं पुनर्गृह्णाति प्राणमेवास्मै पुनर्गृह्णाति हिरण्यमवधाय गृह्णात्यमृतं वै हिरण्यं प्राणः पृषदाज्यममृतमेवास्य प्राणे दधाति शतमानं भवति शतायुः पुरुषः शतेन्द्रज आजुष्केवेन्द्रिये प्रतिष्ठत्यश्वपघ्रापयति प्राजापत्यो वा अश्वः प्राजापत्यः प्राणस्वादेवास्मै योनेः प्राणन्निर्मिमीते विवा एतस्य यज्ञश्छिद्यते यस्य पृषदाज्यग्स्कन्दति वैष्णव्यर्चा पुनर्गृह्णाति यज्ञो वै विष्णुर्यज्ञेनैव यज्ञकं सन्तनोति देवसवितरे तत्ते प्राह तत्प्रच सुवप्रच यज बृहस्पतिर्ब्रह्मायुष्मत्या रुचो मागाततनूपात् साम्नः सत्याव आयुषः सन्तु सत्या आकूतजरतन्त सत्यं च वदतस्तुत देवस्य सवितुः प्रसवे स्तुतस्य स्तुतमस्योर्जं मह्यग्स्तुतन्दुः मामा स्तुतस्य स्तुतङ्गं यात् शस्त्रस्य शस्त्रमस्योर्जं मह्यगुं शस्त्रन्दुः मामा शस्त्रस्य शस्त्रङ्गं यादिन्द्रयावन्तो वनामहे धुक्षीमहि प्रजामिषम् सामे सत्याशीरदेवेषु भूयाः ब्रह्मवर्चसं मागं यात् यज्ञो बभूवस आपभूवस प्रजज्ञे स वा वृथे स देवानामधिपतिर्बभूवसो अस्माकम् अधिपतीन् करोतु वजग्स्यामपतजोरयीणाम् यज्ञो वा वै यज्ञपतिन्दुहे यज्ञपतिर्वा यज्ञं दुहे स यस्तदशस्त्रयोर्दोहमविद्वान् यजते तं यज्ञो दुहे स इष्ट्वा पापीयान् भवति यजेन जोर्दोहं विद्वान् यजते स यज्ञं दुहे स इष्ट्वा वसीयान् भवति स्तुतस्य स्तुतमस्योर्जं मह्यग्स्तुतं दुहा मामा स्तुतस्य स्तुतमस्योर्जं स्तुतस्य स्तुतङ्गं यात् शस्त्रस्य शस्त्रमस्योर्जं मह्यगुं शस्त्रं दुहा मामा शस्त्रस्य शस्त्रङ्गं यादित्या हैषवैस्तुतशस्त्रयोर्दोहस्तं य एवं विद्वान् यजते दुहजेव यज्ञमिष्ट्वावसीयान् भवति श्येनाजपत्वने स्वाहा वट्स्वजमभिगोर्ताय नमो विष्टम्भाय धर्मणे स्वाहा वट्स्वजमभिगोर्ताय नमः परिधये जनप्रथनाय स्वाहा वट्स्वजमभिगोर्ताय नम ऊर्जे होत्राणाग स्वाहा वट्स्वजमभिगोर्ताय नमः पयसे होत्राणाग स्वाहा वट्स्वजमभिगोर्ताय नमः प्रजापतये मनवे स्वाहा वट्स्वजमभिगोर्ताय नमः ऋतमृतपास्वर्वाट् स्वाहा वट्स्वजमभिगोर्ताय नमस्त्रम्पन्तागुं होत्रामथोर्घृतस्य यज्ञपतिमृषज एन साहुः प्रजानिर्भक्तानुतप्यमानामथव्यौ स्तोकापपतौरराधा सन्नस्ताभ्यागो सर्जत विश्वकर्मा घोरार्षदो नमो अस्त्वेभ्यः चक्षुषजेषां मनसश्च सन्धो बृहस्पतये महिषद्युमन्नमः नमो विश्वकर्मणे सवुपात्वस्माननन्यान् सोमपान् मन्यमानः प्राणस्य विद्वान् समरेण धीरजेनश्च कृवान् महिबद्धजेषां तं विश्वकर्मन् प्रमुञ्जा स्वस्तजेजे भक्षयन्तो नवसून्यान्धुः यानग्नजोन्वदप्यन्त धृष्णिजा इयन्तेषामवजादुरुष्ट्यै स्वृष्टिन्नस्तान् कृणोति विश्वकर्मा नमः पितृभ्यो अभियेनो अख्यनयज्ञकृतो यज्ञकामास्सु देव अकामा वो दक्षिणान्ननीनिममानस्तस्मा देन सः पापयिष्टा यावन्तो वै सदस्यास्ते सर्वे दक्षिण्यास्तेभ्यो यो दक्षिणान्ननजेदैभ्यो वृश्चेदगद्वै ईश्वकर्मणानि जहोति सदस्यानेव तत्प्रीणात्यस्मे देवासो वपुषे जगत्सदजमाशिरातं पति वा मम श्नुतः पुमान् पुत्रो जायते विन्दते वस्वथ विश्वे अरपाये धते गृहः आशीर्दाया दम्पती वा मम श्नुतामरिष्टो रागस्य च तागुं समोकसा य आसि तत्सन्दुग्धं कुम्भ्या सहेष्टेन जामन्नमतिं जहातु सः सर्पिर्ग्रीवी पीवर्यस्य जाया पीवानः पुत्रा अकृशासो अस्य सहजा निर्यस्सु मखस्य मान इन्द्रायाशिरगुं सह कुम्भ्यादात् आशीर्मवूर्जमुतसु प्रजास्त्वमिषं दधातु द्रविणगुं सवर्चसं सञ्जयन् क्षेत्राणि सहसाहमिन्द्रकृण्वानो अन्यागुम् अधरान् सपत्नान् भूतमसि भूते माथा मुखमसि मुखं भूया सन्ध्या वा पृथिवीभ्यां त्वा परिगृह्णामि विश्वे त्वा देवा वै ईश्वानराः प्रच्छ्यावजन्तु दिवि देवान् दृगुहान्तरिक्षे वयागुंसि पृथिव्यां पार्थिवान् ध्रुवं ध्रुवेण हविषावसोमन्नजामसि यथा नः सर्वमिज्जगदयक्ष्मगो सुमना असत् यथा न इन्द्र इद्विषः केवलीः सर्वाः समनसः करत् यथा नः सर्वा इद्विषोऽस्माकं केवलीरसन् यद्वै होता ध्वर्यमभ्याः क्वजते वज्रमेनमभिप्रवर्तयत्युक्थशा इत्याह प्रातः स वनं प्रतिकीर्य
त्रीण्येतान्यक्षराणि त्रिपदा गायत्री गायत्रं प्रातः सवनं गायत्रिकैव प्रातः सवने वज्रमन्तर्धत्त उक्थं वाचीत्याहमाद्यन्दिनगो सवनं प्रतिकीर्य चत्वार्येतान्यक्षराणि चतुष्पदा त्रिष्टुप्त्रैष्टुभं माध्यन्दिनगुं सवनं त्रिष्टुभैव माध्यन्दिने सवने वज्रमन्तर्धत्त उक्थं वाचीन्द्राजेत्याह तृतीयसवनं प्रतिकीर्य सप्तैतान्यक्षराणि सप्तपदा शक्वरीशात्परो वज्रो वज्रेणैव तृतीयसवने वज्रमन्तर्धत्ते ब्रह्मवादिनो वदन्ति सत्त्वा अध्वर्युः स्याद्यो यथा सवनं प्रतिगरे छन्दागुंस सम्पादये तेजः प्रातः सवन आत्मं दधीतेन्द्रियं माध्यन्दिने सवने पशुगुस्तृतीयसवन इत्युक्थशा इत्याह प्रातः सवनं प्रतिकीर्य त्रीण्येतान्यक्षराणि त्रिपदा गायत्री गायत्रं प्रातः सवनजेव प्रतिगरे छन्दागुंसि संवादयत्यथो तेजो वै गायत्री तेजः प्रातः सवनं तेजगेव प्रातः सवन आत्मं धत्त उक्थं वाचीत्याहमाद्यन्दिनगुं सवनं प्रतिकीर्य चत्वार्येतान्यक्षराणि चतुष्पदा त्रिष्टुप्त्रैष्टुभं माध्यन्दिनगुं सवनं माध्यन्दिनजेव सवने प्रतिगरे छन्दागुंसि संवादयत्यथो इन्द्रियं वै त्रिष्टुकिन्द्रियं माध्यन्दिनगुं सवनमिन्द्रजमेव माध्यन्दिने सवन आत्मं धत्त उक्थं वाचीन्द्राजेत्याह तृतीयसवनं प्रतिकीर्य सप्तैतान्यक्षराणि सप्तपदा शक्वरीशाक्वराः पशवो जागतं तृतीयसवनजेव प्रतिगरे छन्दागुंस सम्पादयत्यथो पशवो वै जगति पशवस्तृतीयसवनं पशूनेव तृतीयसवन आत्मं धत्ते यद्वै होता आध्वर्यमभ्याह्वयत आव्यमस्मिन् ददाति तद्यन्नापहनीत पुरास्क संवत्सरात् गृह आवे वीरञ्छोगो सामोदयवेद प्रत्याह्वगते तेनैव तदपहते यथा वा आयतां प्रतीक्षत एव मध्वर्यः प्रतिगणं प्रतीक्षते यदभिप्रतिगृणीयाद्यथायतया संरक्षते तादृगेव तद्यथर्थर्चाल्लुप्येत यथा तावद्भ्यो हीयते तादृगेव तत्प्रबाहुवा ऋत्विजामुद्गीथा उद्गीथदेवोद्गातृणामृतः प्रणव उक्थशकंसिनां प्रतिगरोध्वर्यूणाम् एवं विद्वां प्रतिगृणात्यन्नाददेव भवत्यास्य प्रजायां वाजीजागत इयं वै होता सावध्वर्यरदासीनश्चकुंसत्यस्या एव तद्धोता नैत्यास्त इव हीयमथो जिमामेव तेन गजमानो दुहे यत्तिष्ठन् प्रतिगृणात्यमुष्यादेव तदद्धर्जुर्णैतिष्ठति वह्यसावथो अमुमेव तेन गजमानो दुहे यदासीनस्य कुंसति तस्मादितः प्रधानं देवा उपजीवन्ति यत्तिष्ठन् प्रतिगृणाति तस्मादमुतः प्रधानं मनुष्या उपजीवन्ति यत्प्रागासीनस्य कुंसति प्रत्यङ्तिष्ठन् प्रतिगृणाति तस्मात् प्राचीनकुरेतो धीयते प्रतीचीः प्रजा जायन्ते यद्वै होता आध्वर्यमभ्याह्वयते वज्रमेनमभिप्रवर्तयति पराङ्गावर्तते वज्रमेव तन्निकरोति उपजामगृहीतोऽसि वाक्षसदसि वाक्पाभ्यां वाक्कृतुपाभ्यामस्य यज्ञस्य ध्रुवस्याध्यक्षाभ्यां गृह्णाम्युपजामगृहीतोऽस्कृतसदसि चक्षुष्पाभ्यां वाक्कृतुपाभ्यामस्य यज्ञस्य ध्रुवस्याध्यक्षाभ्यां गृह्णाम्युपजामगृहीतोऽसि श्रुतसदसि श्रोत्रपाभ्यां वाक्कृतुपाभ्यामस्य यज्ञस्य ध्रुवस्याध्यक्षाभ्यां गृह्णामि देवेभ्यस्ता विश्वदेवेभ्यस्ता विश्वेभ्यस्ता देवेभ्यो विष्णुरुक्रमैषते सोमस्तको रक्षस्वतन्ते दुश्चक्षामावक्षन्मयवसुः पुरोवसुर्वाक्पा वाचं मे पाहि मयवसुर्विदद्वसश्चक्षुष्पाश्चक्षुर्मे पाहि मयवसुः संयद्वसः श्रोत्रपा श्रोत्रं मे पाहि भूरसि श्रेष्ठो रश्मीनां प्राणपाः प्राणं मे पाहि धूरसि श्रेष्ठो रश्मीनामपानपा अपानं मे पाहि यो न इन्द्रवायो मित्रावरुणावश्विनावभिदासति भ्रातृव्य उत्पिपीते शुभस्पति इदमहन्तमधरं पादयामि यथेन्द्राहमुत्तमश्चेतजानि प्रसो अग्ने तवोतिभिः सुवीराभिस्तरति वाजकर्मभिः यस्यत्वगो सक्ष्यमाभिथ प्रहोत्रे पूर्व्यं वचोग्नजे भरता बृहत् विपाञ्ज्योतिगुंषि बिभ्रतेन वेधसे अग्ने त्रीते वाजिना त्रिशतस्था तिस्रस्ते जिह्वारुतजातपूर्वीः तिस्रवुते तनुवो देववातास्ताभिर्नः पाहि गिरो अप्रयुच्छन् संवाङ्कर्मणा समिषाहि नोमीन्द्रा विष्णु अपसस्पारे अस्य जुषेथा यज्ञन्द्रविणं च धत्तमरिष्टैर्नः पतिभिः पारजन्ता उभाजज्ञथुर्नपराजयेथेन पराजज्ञेकतरश्च नैनोः इन्द्रश्च विष्णो यदपस्पृथेथां त्रेधा सहस्रं विततैरजेथां त्रीण्याजुगुंशितवजातवेदस्तिस्र आजानीरुषसस्ते अग्ने ताभिर्देवानामवो यक्षि विद्वानथा भवयजमानागशिञ्जोः अग्निस्त्रीणि त्रिधातून्याक्षेत विदथा कविः सत्रीगुम्रेकादशागुम् इह यक्षच्च विप्रयच्छनो विप्रो दूतः परिष्कृतः नभन्तामन्यके समे इन्द्राविष्णुदृगुं हिताः शम्बरस्य न वपरो नवतिं च श्न्यथिष्टं शतं वर्चिनः सहस्रं च साकगुं हथो अप्रत्यसुरस्य वीरान् उत मातामहिषमन्ववेन दमीत्वा जहति पुत्रदेवाः था ब्रवीद्वृत्रमिन्द्रो हनिष्यन् सखे विष्णो
वितरं विक्रमस्व। तृतीयकाण्डे द्वितीयः प्रश्नः समाप्तः। ओम।